प्रकृतैतावत्वाधिकरणम्। प्रकृतैतावत्वं हि प्रतिषेधति ततो ब्रवीति च भूयः। अत्र बृहदारण्यके मूर्तामूर्तब्राह्मणम् इति अस्ति। तत्रैव नेति नेति इति वाक्यम् उपलभ्यते। तं सन्दर्भमादाय विचारः। निर्धर्मकं ब्रह्मस्वरूपं श्रुत्या विवक्षितम् इत्येतत् निरूपणायैव विचारः। अत्र अहं तत् प्रकरणं कथं वर्तते इति संग्रहेण अत्र लिखितं ब्रह्मविद्याभरणे तत् पठामि। यतः अत्र कृत्स्नः वाक्यसन्दर्भः विषयीकर्तव्यः अस्ति। किमपि एकं वाक्यम् आदाय विचारो न, तस्मात् सः सन्दर्भः ज्ञातव्यः। अतः ब्रह्मविद्याभरणं पठ्यते मया। अयमत्र विषयः। द्वेवाव ब्रह्मणो रूपे मूर्तं चैवामूर्तं च इति ब्रह्मणो रूपद्वयं प्रस्तुत्य तदेतत् मूर्तं यदन्यत् वायोश्च अन्तरिक्षाच्च इति वाक्येन भूतत्रयात्मकं ब्रह्मणो रूपं मूर्तमिति निरूप्य तत् कार्यत्वेन आदित्यमण्डलं निरूपितं। तस्य एतस्य भूतस्य एष रसो य एष तपति इति वाक्येन यद्यपि आदित्यमण्डलं पञ्चीकृत पञ्चभूतकार्यं तथापि त्रयाणां भूतानाम् अतिस्पष्टत्वसाम्येन तत्कार्यत्वम् आदित्यमण्डलस्य दर्शितम्। अथ अमूर्तं वायुश्चान्तरिक्षञ्च इति भूतद्वयम् अमूर्तत्वेन प्रतिपाद्य। पश्यन्तु, इदमेव मूर्तं च अमूर्तं च इति। मूर्तमित्यनेन भूतत्रयम्, अमूर्तमित्यनेन वायुश्च आकाशश्च इति। आकाशः इति अन्तरिक्षमिति शब्देन उच्यते। एतत् अमूर्तमिति शब्देन उच्यते। अथ अमूर्तं वायुश्च अन्तरिक्षञ्च इति भूतद्वयम् अमूर्तत्वेन प्रतिपाद्य तत्कार्यत्वेन च आदित्यमण्डलान्तर्वर्ती पुरुषो निरूपितः। तस्यैतस्य अमूर्तस्य एष रसो य एष एतस्मिन् मण्डले पुरुषः इति। यद्यपि च आदित्यमण्डलान्तर्वर्ती पुरुषश्चेतनः न साक्षात् भूतकार्यं, तथापि तच्छरीरस्य भूतकार्यत्वात् तदभेदोपचारेण सोऽपि भूतकार्यत्वेन निरूपितम्। तच्छरीरमपि यद्यपि पञ्चभूतकार्यं, तथापि अस्पष्टत्वसामान्याद् वायुवाकाशकार्यत्वम् उक्तम्। एवमुक्तं मूर्तामूर्तप्रपञ्चम् इत्यधिदैवतम् इति देवतासम्बन्धित्वेन उपसंहृत्य इदं सर्वम् अधिदैवतम् इति उपसंहारकृतः। अथ अध्यात्मम् इति शरीरान्तर्गततया मूर्तामूर्तनिरूपणं प्रस्तुत्य शरीरस्य अन्तरपि मूर्तामूर्तविभागं प्रदर्शयामि इत्यारभ्य इदमेव मूर्तं यदन्यत् प्राणाच्च यश्च अयम् अन्तरात्मन् आकाशः योऽयम् अन्तरात्मन् शरीरे, अन्तरात्मन् नाम शरीरे इत्यर्थः, अन्तरात्मन् शरीरे आकाशः तस्मात् यदन्यत् इत्यर्थः इति वाक्येन शरीरारम्भकं तेजोबन्नात्मकम् आध्यात्मिकं मूर्तं निरूप्य तत्कार्यत्वेन चक्षुर्गोलकं निरूपितं। तस्य एतस्य मूर्तस्य एष रसो यच्चक्षुः इति गोलकस्य पाञ्चभौतिकत्वेपि स्पष्टत्वाभिप्रायं भूतकार्यत्वं भूतत्रयकार्यत्वम् उक्तम्। अथ अमूर्तं प्राणश्च यश्चायम् अन्तरात्मन् आकाशः इति शारीरं वायुम् आकाशञ्च अमूर्तत्वेन निरूप्य तत्कार्यत्वेन लिङ्गशरीरं निरूपितम् अस्पष्टत्वसामान्यात्। तस्यैतस्य अमूर्तस्य एष रसो योऽयं दक्षिणेक्षन् पुरुषः इति। लिङ्गशरीरस्य पुरुषपदप्रतिपाद्यता च पुरुषतादात्म्येन। यद्यपि च तत् सर्वशरीरव्यापी, तथापि तदभिमानिनः हिरण्यगर्भस्य आदित्यरूपस्य इन्धोह वै नामैष योऽयं दक्षिणेक्षन् पुरुषः इति शास्त्रेण दक्षिणाक्षिस्थानत्वावगमात् तदभेदोपचारेण लिङ्गशरीरमपि दक्षिणाक्षिस्थत्वेन निरूपितं। तदनन्तरञ्च तस्यः एतस्य पुरुषस्य रूपं यथा माहारजनं वासः, माहारजनं नाम महारजनस्य विकारः, महारजनमयम् इति वा। महारजनम् इति पुष्पविशेषः, कुसुम्भपुष्पमुच्यते। माहारजनं वासः, तत्र वस्त्रे तस्य वर्णः लिप्तश्चेत् यथा भवति तथा। पुरुषस्य रूपं कथं भवति इत्युक्ते माहारजनं वासः यथा, पाण्डवादिकं यथा
इन्द्रियगोपो यथा अग्नि अर्चिः यथा पुण्डरीकं यथा सकृद्विद्युतम् इति नामरूपवत्तया लिङ्गशरीरं निरूपितं। नाम किमपि नास्ति, एतैः उदाहरणैः नामरूपादिकं तु उपाधिकृतं पुरुषे आरोप्यते इति प्रतीयते। उपपादनाय एतानि उदाहरणानि उक्तानि। लिङ्गशरीरमेव नामरूपवत् तत्सम्बन्धेन पुरुषे तथा भवति इति। माहारजनं हरिद्रा कुसुम्भं वा तेन रक्तं वासः महारजनं हरिद्रा कुसुम्भं वा तेन रक्तं वासः माहारजनं। पाण्डुश्च एवं पाण्डुश्वेतम् अविलोमविकारभूतं कम्बलादिकम् आविकम् इत्युक्ते जन्तोः अविः इति प्राणिविशेषः जन्तुः, तस्य रोमसमूहेन उत्पादितं। यो वर्षास्वतिरिक्तवर्णतया आविर्भवति कीटविशेषः सः इन्द्रगोपः। इन्द्रगोपशब्दस्य अर्थः सकृद्विद्युतं विद्युत्, सकृदुदिता विद्युत् इत्यर्थः। अमुमर्थं सङ्गृह्णाति द्वे वाव इत्यादिना दर्शयति इत्यन्तेन इति भाष्यस्य अवतारिका दत्ता। अस्तु, एतादृशसन्दर्भः तत्र अस्ति। इदानीं भाष्यं पठ्यते। मूर्तामूर्तब्राह्मणमिति अस्य नाम। इदानीं भाष्यं पठ्यते। द्वे वाव ब्रह्मणो रूपे मूर्तं चैवामूर्तं च इत्युपक्रम्य पञ्चमहाभूतानि द्वैराश्येन प्रविभज्य मूर्तम् अमूर्तम् इति द्वाभ्यां विभागाभ्यां प्रदर्श्य अमूर्तरसस्य च पुरुषशब्दोदितस्य माहारजनादीनि रूपाणि दर्शयित्वा, माहारजनादीनि रूपाणि इत्युक्ते तदुपमितानि रूपाणि इत्यर्थः, दर्शयित्वा पुनः पठ्यते। अथात आदेशो नेति नेति न ह्येतस्मात् इति नेत्यन्यत् परमस्ति इति। अथात आदेशः उपदेशः, एतावत्पर्यन्तम् उक्त्वा इतः परम् उपदेशः क्रियते। नेति नेति अयम् उपदेशः। नेति नेति न ह्येतस्मात् एतस्मात् नेति इति नेत्यन्यत् परमस्ति इति। एवम् एकं वाक्यं। तत्र कोऽस्य प्रतिषेधस्य विषयः इति जिज्ञासामहे। अस्य अधिकरणम् एतदर्थमेव, इदमधिकरणम् एतदर्थमेव। वस्तुगत्या सरलमेव, अधिकरणे कोऽपि क्लेशो नास्ति, प्रसिद्ध एव विषयः। तत्र कोऽस्य प्रतिषेधस्य विषयः इति जिज्ञासामहे। न ह्यत्र इदं तत् इति विशेषितं किञ्चित् प्रतिषेध्यम् उपलभ्यते। अत्र इदं किं प्रतिषेध्यम् इति स्पष्टं नास्ति, तस्मात् विचारः विशिष्य शब्देन नोपस्थापितम्। एकं महदेकं प्रकरणम् उपक्रान्तम्, अनन्तरं नेति नेति इति वाक्यमागतं, तावदेव। तर्हि किं कर्तव्यम्? इति शब्देन तु अत्र प्रतिषेध्यं किमपि समर्प्यते इति तु जानीमः। इति न इति वर्तते। तर्हि इति शब्दः प्रतिषेध्यसमर्पकः अस्ति। नेति नेति इति परत्वात् नञ्योगस्य, नाम इति शब्दसमभिव्याहृतः नञि वर्तते। नञश्च प्रतिषेधपरत्वं किं प्रतिषेध्यम् इति शब्देन उपस्थाप्यते इति च वक्तव्यम्। इति शब्दश्चायं सन्निहितालम्बनः एवं शब्दसमानवृत्तिः प्रयुज्यमानो दृश्यते। इति शब्दस्य कोऽर्थः इत्युक्ते एवम् इति शब्दस्य योऽर्थः स एव। एवम् इत्युक्ते पूर्वोक्तप्रकारं प्रदर्शयति एव शब्देन, तद्वदेव इति शब्दोऽपि तथैव। इति हस्म उपाध्यायः कथयति इत्यादि लोकव्यवहारेषु तथैव अवगतं। सन्निहितं चात्र प्रकरणसामर्थ्याद् रूपद्वयं सप्रपञ्चं ब्रह्मणः तच्च ब्रह्म यस्य इते द्वे रूपे। पश्यन्तु, अत्र किं सन्निहितम् इत्युक्ते द्वयं सन्निहितम्। एकं तु ब्रह्म, अनन्तरं ब्रह्मणः रूपद्वयं। द्वयं सन्निहितं नाम धर्मः धर्मी च। धर्मः भवति रूपद्वयं, धर्मी भवति ब्रह्म। एतद्वयम् इतः पूर्वं प्रक्रान्तं वर्तते। द्वे वाव ब्रह्मणो रूपे मूर्तं चैवामूर्तं च इत्युपक्रमः। तर्हि ब्रह्मापि प्रक्रान्तं, ब्रह्मणः रूपद्वयं च प्रक्रान्तम् इति कृत्वा एतत् सर्वम् इति शब्देन सङ्ग्रहीतुं शक्यते। तत्र नः संशयः उपजायते, किमयं प्रतिषेधः
रूपे रूपवच्च उभयमपि प्रतिषेधति आहोस्वित् एतदेकतरम् इति विचारः क्रियते। यद्यत् प्रक्रान्तं सर्वं प्रतिषेधति इति यदि उच्यते तर्हि ब्रह्मणोऽपि प्रतिषेधः पर्यवस्यति। तन्मा भूदित्येतदर्थं विचारः कर्तव्यः अस्ति। एतदर्थं पूर्वपक्षं कृत्वा सिद्धान्तः क्रियते इत्येव। किमयं प्रतिषेधः रूपे रूपवच्च, रूपे इति द्विवचनं, रूपद्वयमस्ति, अतः मूर्तं चैव अमूर्तं च इति रूपे, एवं रूपवच्च ब्रह्म उभयमपि प्रतिषेधति आहोस्विदेकतरं। यदाप्येकतरं तदापि किं ब्रह्म प्रतिषेधति रूपे परिशिनष्टि, आहोस्विद् रूपे प्रतिषेधति ब्रह्म परिशिनष्टि। ब्रह्मणः परिशेषं कृत्वा रूपमात्रं निषेधति अथवा रूपस्य प्रतिषेधं कृत्वा ब्रह्ममात्रं परिशेषयति इति वा। तत्र प्रकृतत्वाविशेषात् उभयमपि प्रतिषेधति इति आशङ्कामहे। अयमेव पूर्वपक्षः। प्रकृतत्वाविशेषात् उभयं प्रतिषिध्यते इति। द्वौ चेतौ प्रतिषेधौ द्विः नेति शब्दप्रयोगात्। तत्र पूर्वपक्षिणां युक्तिः नेति नेति इति द्विवारम् उक्तं। तदपि तत्र द्वयोरपि प्रतिषेधः कर्तव्यः इत्यत्र तात्पर्यग्राहको भवति। धर्मस्य धर्मिणश्च, एवञ्च ब्रह्मणोऽपि प्रतिषेधः अवश्यं वक्तव्यः प्रकृतत्वात् इति द्विवारम् इति शब्दप्रयोगात्। तदुक्तं द्वौ चेतौ प्रतिषेधौ द्विः नेति शब्दप्रयोगात्। तयोरेकेन सप्रपञ्चं ब्रह्मणो रूपं प्रतिषिध्यते, अपरेण रूपवद् ब्रह्म इति भवति मतिः। अथवा ब्रह्मैव रूपवत् प्रतिषिध्यते, ब्रह्मैव प्रतिषिध्यते इत्यस्तु। तद्धि वाङ्मनसातीतत्वात् असम्भाव्यमानसद्भावं प्रतिषेधार्हं न तु रूपप्रपञ्चः। ब्रह्म तु प्रतिषेधार्हम् इति पूर्वपक्षिणाम् अभिमानः। कुतः? तस्य अस्पष्टत्वात्। कदाचित् न स्यादपि, काल्पनिकं केवलम् उपासनार्थं कल्पितं किञ्चित् वस्तु इत्यपि स्यात्। तस्य उपदेशस्तु व्यर्थो न, उपासनार्थं कल्पितत्वात् तेन अदृष्टं भवति इति वक्तुं शक्यते। एवञ्च उपासनार्थं परिकल्पितं किमपि रूपं, साङ्कल्पिकं रूपं, तावदेव तस्य अप्रत्यक्षत्वात् वास्तविकाभिप्रायेण तन्नास्ति इति प्रतिषेधः क्रियते इत्यस्तु। रूपवत् प्रपञ्चस्तु तथा न। रूपप्रपञ्चो नाम रूप मूर्तं च अमूर्तं च इति यदुक्तं तत् अस्माकं प्रत्यक्षादिगोचरं वर्तते, तस्मात् प्रतिषेधार्हं न भवति इति। अभ्यासस्तु आदरार्थः इति। अभ्यासस्तु आदरार्थः इति अथवा इति पक्षान्तरे उपपत्तिः वक्तव्या। इति शब्दस्य अभ्यासः द्विवारम् इति शब्दः तर्हि किमर्थम् उक्तः इत्युक्ते आदरार्थः। आदरार्थो नाम आदरप्रदर्शनद्वारा दृढीकरणार्थः इति। दृढीकरणार्थः किं दृढीक्रियते इत्युक्ते ब्रह्मैव अत्र प्रतिषेध्यं, ब्रह्म नास्त्येव इति। एवं प्रपञ्चं परिशिष्टं कृत्वा ब्रह्मण एव प्रतिषेधो भवतु, एवं प्राप्ते ब्रूमः। अयं तु झटित्येव खण्डयितुं शक्यः विषयः। एवं यदि उच्यते तर्हि किं वक्तव्यं? न तावदुभयप्रतिषेधः उपपद्यते शून्यवादप्रसङ्गात्। तर्हि किं कर्तव्यम्? एतदपि न अनालोच्य पूर्वपक्षी पूर्वपक्षं करोति वा इति चेत् तत्र पूर्वपक्षस्य दृढीकरणाय शून्यवादम् आदाय पूर्वपक्षः भवतु इत्येव। शून्यवादं प्रामाणिकं करिष्यामः। यद्यपि शून्यवादस्तु खण्डित इव खण्डनाधिकरणे, परन्तु साक्षात् शून्यवादस्य खण्डनार्थं तदधिकरणं नास्ति, विज्ञानवादस्य खण्डनार्थमेव। कथञ्चित् खण्डितं चेदपि शून्यवादस्तु कयाचित् युक्त्या खण्डितः, तदानीमपि तदुपरि इदानीम् आक्षेपः कर्तुं शक्यते। यतः श्रुत्या एव ब्रह्मणः प्रतिषेधः नाम सर्वप्रतिषेधः क्रियते इति मन्यताम्। तर्हि प्रथमपूर्वपक्षः अथवा इति द्वितीयपूर्वपक्षमादाय मया नोच्यते। प्रथमं कृतः पूर्वपक्षः सर्वनिषेधपक्षः। सर्वनिषेधपक्ष एव मुख्यपक्षो भवतु। शून्यवादस्तु प्रामाणिकः इति समर्थयिष्यामः, नाम निरधिष्ठानकभ्रमः।
निरधिष्ठानकभ्रमं प्रामाणिकं कुर्मः श्रुतिबलात् एतादृशश्रुत्या सर्वप्रतिषेधस्य प्रतीयमानत्वात् शून्यवादमेव प्रामाणिकं इति शून्यवाद एव प्रामाणिकः इति स्थिरीकुर्मः इति एवं रीत्या पूर्वपक्षः अत्र व्यवस्थापनीयः। तस्य च शून्यवादस्य खण्डनं कृत्वा सिद्धान्तश्च वक्तुं शक्यते। अथवा पूर्वपक्षे एव स्थित्वा शून्यवादस्य खण्डनं कृत्वा प्रपञ्चपरिशेषपक्षः कर्तव्यः। प्रपञ्चपरिशेषपक्षः ब्रह्मणस्तु उपासनार्थं कल्पितपदार्थत्वम् आदाय प्रपञ्चपरिशेषपक्षम् आदाय किञ्चित् नास्तिकवाद इव भवति। एवं पूर्वपक्षः कर्तव्यः इति। नास्तिकवादः इत्युक्ते ईश्वरनिषेधपक्षः। ईश्वरनिषेधपक्षमात्रेण नास्तिकवादः इति न वक्तव्यम्। अदृष्टम् अङ्गीकृत्य प्राचीनमीमांसकमतं वर्तते खलु तद्वदेव वस्तुस्वरूपं नापेक्ष्यते, अदृष्टम् अङ्गीकृतम्, अतः दोषो नास्ति इति। ईश्वरः इत्युक्ते अथवा ब्रह्म इत्युक्ते उपासनार्थं कल्पितं किमपि तावदेव, वस्तुतो नास्ति। एवम् अयमपि पक्षः श्रौतः, श्रुत्या एव तथा उच्यते इति। एवञ्च वेदस्य अप्रामाण्यम् आदाय तादृशं नास्तिकत्वं न वदामः, ईश्वरो नापेक्षते इति वा पूर्वपक्षः कर्तव्यः। एवञ्च द्वेधा पूर्वपक्षस्य रीतिः, यदि वा शून्यवादम् अङ्गीकृत्य प्रथमपक्षः अथवा शून्यवादं निराकृत्य ईश्वरनिराकरणपूर्वकं द्वितीयः पक्षः इति। एवं प्राप्ते ब्रूमः न तावदुभयप्रतिषेधः उपपद्यते शून्यवादप्रसङ्गात् कञ्चिद्धि परमार्थम् आलम्ब्य अपरमार्थप्रतिषिध्यते यथा रज्ज्वादिषु सर्पादयः इति। इत्युक्ते सर्वत्र प्रतिषेधाय किञ्चित् आधारम् अपेक्ष्य खलु, अधिष्ठानं किञ्चित् सत्यम् अपेक्ष्य अन्यत् प्रतिषेद्धुं शक्यते। सर्वं प्रतिषिध्यते इति पक्षस्तु नैव सम्भवति। तच्च परिशिष्यमाणे कस्मिंश्चित् भावे अवकल्पते। कश्चित् पदार्थः भावपदार्थः यदा परिशिष्यते तदा एव निषेधः सम्भवति। उभयप्रतिषेधे तु कोऽन्यो भावः परिशिष्येत। उभयमपि यदि प्रतिषिध्यते तर्हि किमपि न परिशिष्यते इति स्यात्। अपरिशिष्यमाणे च अन्यस्मिन् यः इतरः प्रतिषेद्धुम् आरभ्यते तस्य प्रतिषेद्धुम् अशक्यत्वात् तस्यैव परमार्थत्वापत्तेः प्रतिषेधानुपपत्तिः। पश्यन्तु, अततो गत्वा यः प्रतिषेधं करोति तस्य वा परिशेषः अपेक्षते, अन्यथा सोऽपि नास्ति इत्यायाति। सर्वं प्रतिषिध्यते इत्युक्ते प्रतिषेधोऽपि नास्ति प्रतिषेधापि नास्ति इत्यायाति, तर्हि प्रतिषेधोऽपि न सिद्ध्यति इति। स्ववचनविरोधः एव स्यात्। प्रतिषेधस्तु साधनीयश्चेत् प्रतिषेधः अपेक्षते, प्रतिषेधनक्रिया अपेक्षते। तदपि सर्वान्तर्गततया प्रतिषेध्यम् इत्युच्यते चेत् प्रतिषेधो न सिद्ध्यति इत्येव। तस्मात् एतादृशप्रतिषेधः कर्तुं न शक्यते इति कृत्वा शून्यवादः अयुक्तः। नापि ब्रह्म न अनिर्वचनीयत्वं वक्तुमपि प्रथमतः प्रतिषेधः वक्तव्यः खलु। प्रतिषेधस्य प्रक्रिया एव न घटते इति वदामि भोः। प्रतिषेधनप्रक्रियायां तत्र पश्यन्तु, अनिर्वचनीयतावादः इत्यस्य अर्थः कः? सर्वम् अनिर्वचनीयम् इति वादः। सर्वस्य अनिर्वचनीयतां वक्तुं सर्वस्य प्रतिषेधः प्रथमतः व्यवस्थापनीयः। अनन्तरं प्रतिषिद्धत्वान्यथानुपपत्या अनिर्वचनीयत्वं वक्तव्यं, यथा अस्माभिः प्रपञ्चस्य अनिर्वचनीयत्वम् उच्यते। तदर्थं प्रथमतः प्रतिषेधपदार्थः उपपादनीयः। प्रतिषेधपदार्थस्य उपपादनार्थमेव किञ्चित् अप्रतिषेध्यम् आलम्ब्यैव प्रतिषेधः उपपादयितुं शक्यते इति। अन्ततो गत्वा प्रतिषेधः अपेक्षते, सोऽपि नास्ति इत्युक्ते प्रतिषेधोऽपि न सिद्ध्यति इति स्थिते सर्वम् अनिर्वचनीयम् इति समर्थयितुं न शक्यते इति। वेदान्तरीत्या तु यः प्रतिषेधः तस्य पारमार्थिकं स्वरूपं सत्यम् अङ्गीकृतं, तस्मात् क्लेशो नास्ति इत्येव।
नापि ब्रह्मप्रतिषेधपक्षः प्रतिषेधः उपपद्यते। इदानीं द्वितीय अथवा इति पूर्वपक्षः, तस्य खण्डनं। नापि ब्रह्मप्रतिषेधः उपपद्यते ब्रह्मते ब्रवाणि इत्याद्युपक्रमविरोधात्। ब्रह्मते ब्रवाणि इति उपक्रमे वर्तते। अतः उपक्रमे वर्तते इत्युक्ते वस्तुगत्या अस्य प्रकरणस्य मूर्तामूर्तब्राह्मणस्य अयम् उपक्रमो न, किन्तु इतः पूर्वम् अजातशत्रुब्राह्मणम् इति वर्तते। तत्र अयम् उपक्रमः। तस्य उपक्रमस्य अत्र कथम् उपयोगः इत्युक्ते तत्र विच्छेदो नास्ति इति। विच्छेदो नास्ति, समानः विषयः अनुवर्तमानः अस्ति इति कृत्वा तमेव उपक्रमम् अत्र स्वीकृत्य उपपादनं कृतम्। अत्र ब्रह्मविद्याभरणं पठामि। अजातशत्रुब्राह्मणम् अत्र अत्र अत्रापि पठामि, पश्यन्तु, शृण्वन्तु। ननु नायं मूर्तामूर्तब्राह्मणे उपक्रमः, अपि तु अजातशत्रुब्राह्मणे। अतः कथं तदनुसारेण एतस्य ब्रह्मप्रतिषेधे तात्पर्यं नास्ति इति वक्तुं शक्यम् इति। एतदादाय कथम् अत्र उपपत्तिरुच्यते इति चेत् उच्यते अजातशत्रुब्राह्मणे हि उपसंहारो भवति तस्योपनिषत् सत्यस्य सत्यमिति प्राणा वै सत्यं तेषामेष सत्यम् इति। इदं वाक्यं प्रसिद्धं युष्माकं। तस्योपनिषत् सत्यस्य सत्यमिति प्राणा वै सत्यं तेषामेष सत्यम् इति तत्रैव वर्तते इदं वाक्यं। तदनन्तरं च शिशुब्राह्मणम् इति अस्ति, प्राणोपासनाविषयम्। अनन्तरं च मूर्तामूर्तब्राह्मणं, तदन्ते च पुनः पठ्यते अथ नामधेयं सत्यस्य सत्यमिति प्राणा वै सत्यं तेषामेष सत्यम् इति। अतः अयमर्थः अवगम्यते किम् अजातशत्रुब्राह्मणे वक्तव्यत्वेन प्रस्तुतस्य ब्रह्मणः यत् सत्यस्य सत्यत्वम् उक्तं तत्र प्रथमसत्यशब्दोदितप्राणालम्बनमुपासनं प्रसङ्गात् शिशुब्राह्मणे निरूप्य। तत्र शिशुब्राह्मणमिति मध्ये यदस्ति तत् प्रसङ्गादागतमिति कृत्वा प्रसङ्गादागतेन विच्छेदो न जायते इति सिद्धान्तः अस्ति। प्रसङ्गात् यत् उच्यते तेन विच्छेदो न भवति, प्रसङ्गादेव खलु उक्तम्। अतः शिशुब्राह्मणे यद् उपासनं विहितं तत्तु प्रसङ्गात्, अतः प्रकरणविच्छेदो नास्ति। सत्यस्य सत्यम् इति यद् उपक्रान्तं तद् इदानीं वक्तव्यम् इत्येतदर्थम् इदानीं मूर्तामूर्तब्राह्मणम् आरभ्यते इति। यत् परमसत्यं ब्रह्मणो द्वितीयेन सत्यशब्देन उपक्षिप्तम् एवं किल। सत्यस्य सत्यं तेषामेष सत्यम् इत्युक्ते परमसत्यम् इत्यर्थः। तदेव तत् किम् इत्युक्ते ब्रह्मैव इति निरूपणम् अपेक्षते। अतः सत्यशब्देन तदेव उपक्षिप्तं तत् प्रपञ्चप्रतिषेधेन प्रदर्शयितुं मूर्तामूर्तब्राह्मणम् इति। एवञ्च अजातशत्रुब्राह्मणे यत् प्रतिज्ञातं तस्य निरूपणार्थमेव मूर्तामूर्तब्राह्मणम् आगतम् इति कृत्वा सर्वं मिलित्वा एकं प्रकरणम् इति कल्पयितुं शक्यते विषयदृष्ट्या। अतः अजातशत्रुब्राह्मणस्य आरम्भे विद्यमानं वाक्यं भाष्यकारैः अत्र उदाहृतं ब्रह्मते ब्रवाणि इत्यादि उपक्रमविरोधादिति अनेन उदाहृतम् इति अत्र व्याख्यानम्। एवञ्च ब्रह्मणप्रतिषेधो न घटते इत्येतदर्थम् अयम् उपक्रमः तात्पर्यग्राहकतया प्रदर्शितः। अनन्तरम् अन्यत्र विद्यमानान्यपि वाक्यानि प्रदर्श्यन्ते। असन्नेव स भवति असद्ब्रह्मेति वेद चेत् इत्यादि निन्दाविरोधात्। ब्रह्म असदिति वेद तर्हि असन्नेव सः भवति इति निन्दा श्रूयते तैत्तिरीये। अस्तीत्येवोपलब्धव्यः इति कठे इत्यवधारणविरोधात्। सर्ववेदान्तव्याकोपप्रसङ्गाच्च। एवं सर्वाणि वेदान्तवाक्यानि अन्ततो गत्वा ब्रह्मणि पर्यवस्यन्ति इत्येतत् वक्तव्यं, तदपि न स्यात्। वाङ्मनसातीतत्वमपि ब्रह्मणो न अभावाभिप्रायेण अभिधीयते। ब्रह्मणो वाङ्मनसातीतत्वमुच्यते, तद् अभावाभिप्रायेण न हि महता परिकरबन्धेन ब्रह्मविदाप्नोति परं सत्यं ज्ञानमनन्तं ब्रह्म इत्येवमादिना वेदान्तेषु ब्रह्म प्रतिपाद्य तस्यैव पुनः अभावः अभिलप्येत। प्रक्षालनाद्धिपङ्कस्य दूरादस्पर्शनं वरम् इति हि न्यायः। यदि निषेधाय चेत् नैव उच्येत, आरम्भे एव नोच्येत, न वक्तव्यम् इत्येव स्यात्। प्रतिपादनप्रक्रिया त्वेषा यतो वाचो निवर्तन्ते अप्राप्य मनसा सह
इति। यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इति उक्तं खलु, तस्यापि अभिप्रायः कः इत्युक्ते प्रतिपादयितुं न शक्यते इति न, प्रतिपादनप्रक्रियायां विशेषो वर्तते इति। यतो वाचो निवर्तन्ते इत्युक्ते शक्त्या न प्रतिपाद्यते एवं खलु। लाक्षणिकं स्वरूपं लक्षणावृत्तिमादाय स्वरूपं स्वीकर्तव्यं, न तु सर्वत्र वाच्यार्थमादाय। यतः लक्ष्यं स्वरूपं तत् निर्धर्मकस्य पदार्थस्य शक्त्या प्रतिपादनं न सम्भवति इत्याद्यभिप्रायेण यतो वाचो निवर्तन्ते इत्युक्तं भवति। किमुक्तम्? एतदुक्तं भवति वाङ्मनसातीतं अविषयान्तः पाति प्रत्यगात्मभूतं नित्यशुद्धबुद्धमुक्तस्वभावं ब्रह्म इति। तस्मात् ब्रह्मणो रूपप्रपञ्चं प्रतिषेधति परिशिनष्टि ब्रह्म इत्यभ्युपगन्तव्यम् इति। वाङ्मनसातीतत्वमुच्यते, प्रतिपादनप्रक्रिया त्वेषा। अध्यारोपापवादन्यायेन प्रतिपाद्यते इति। ब्रह्मणः प्रतिपादनम् अध्यारोपापवादेन क्रियते, अपवादन्यायेन क्रियते। एतदर्थं रूपाणि सर्वाणि उक्त्वा अनन्तरं नेति नेति इति निषेधं कृत्वा तत् निषेधावधित्वेन ब्रह्मणः उपस्थापनं क्रियते। यावत्पर्यन्तं निषेधः क्रियते तावत्पर्यन्तं कृत्वा, कर्तुं शक्यते तावत्पर्यन्तं कृत्वा, यद् अनिषेध्यं स्वरूपं तस्य परिशेषं सम्पाद्य ब्रह्मोपदेशः क्रियते। इयञ्च उपदेशस्य रीतिः इयम् इति। एवञ्च एतावता ब्रह्मणो नास्तित्वं तत्र न अभिप्रेतं, किन्तु अस्तित्वमेव इति। तदेतदुच्यते। इदानीं एतदुक्तं भवति वाङ्मनसातीतम् अविषयान्तः पाति इति खलु। अविषयान्तः पाति इत्यस्य कः अर्थः? विषयभिन्नम् इत्यर्थः। विषयभिन्नम् इत्यर्थः। विषयान्तः पाति न विषयानन्तः पाति इति। अनन्तर्गतम् इत्यर्थः। विषयेषु अनन्तर्गतम् इत्युक्ते विषयो न इत्यर्थः। यदि विषयः स्यात् तर्हि बाह्यत्वादेव तत् प्रतिपादयितुं शक्यते खलु सम्यगेव। यदि रूपवत् सत्प्रपञ्चं वस्तु तर्हि प्रतिपादयितुं शक्यते। किमर्थं तर्हि एवं शक्त्या एव प्रतिपादयितुं शक्यते। तर्हि यतो वाचो निवर्तन्ते इति किमर्थं वक्तव्यम् इति। अतः अनेनापि इदमपि वचनं तात्पर्यग्राहकं, तत्र निष्प्रपञ्चमेव ब्रह्मस्वरूपम् इत्यत्र। तत्र अविषयान्तः पाति इति कथं समस्तं वदमस्ति? अविषये अन्तः पाति इति न वक्तव्यं। न विषयान्तः पाति इति शब्दं प्रथमतः निष्पाद्य नञ् समासः कर्तव्यः। न विषयान्तः पाति अविषयान्तः पाति। विषयान्तः पाति इत्युक्ते विषयकोटौ अन्तः पाति खलु। विषयकोटिप्रविष्टं। विषयकोटिप्रविष्टं विषयकोटि अप्रविष्टम्। विषयकोटिप्रविष्टं विषयः इति यावत् तावदेव। तदेतदुच्यते। इदानीं सूत्रयोजनं। प्रकृतैतावत्त्वं हि प्रतिषेधति इति। प्रकृतैतावत्त्वं हि प्रतिषेधति, सूत्रं पश्यन्तु। प्रकृतैतावत्त्वं हि प्रतिषेधति ततो ब्रवीति च भूयः इति सूत्रं। प्रकृत एतावत्त्वं हि प्रतिषेधति कोऽर्थः? प्रकृतं यत् एतावत्त्वम्, एतावत् इत्यस्य एतावत्त्वम् इयत्तापरिच्छिन्नं। प्रकृतं किम्? एतावत्। प्रकृतम् एतावत् इयत्तापरिच्छिन्नं मूर्तामूर्तलक्षणं ब्रह्मणो रूपम् इदमेव प्रकृतं। तत् एष शब्दः प्रतिषेधति। एष शब्दः कः शब्दः? नेति नेति इति शब्दः। तद्धि प्रकृतं प्रपञ्चितं च पूर्वस्मिन् ग्रन्थे अधिदैवतम् अध्यात्मं च तज्जनितमेव च वासनालक्षणम् अपरं रूपम् अमूर्तम् अमूर्तरसभूतं शब्दोदितं लिङ्गात्मव्यपाश्रयं महारजनाद्युप उपमादिभिर्दर्शितम्। इदं सर्वम् इदानीं मया तत्र प्रकरणस्य व्याख्यानकाले ब्रह्मविद्याभरणं पठित्वा उक्तम्। अमूर्तरसस्य पुरुषस्य चक्षुर्ग्राह्य रूपयोगित्वानुपपत्तेः, अतः अमूर्तमिति उक्तम्।
तदेतत् सप्रपञ्चं ब्रह्मणो रूपम्। अत्र एकः विषयः, मूर्तम् अमूर्तम् इत्यस्य नैयायिकपरिभाषा अत्र विवक्षिता नास्ति। मूर्तम् इत्युक्ते परिच्छिन्नपरिमाणवत्वं, मूर्तत्वं इत्यादिकं, अथा गतिमत्वं, क्रियाश्रयत्वम् इत्यादि विवक्षा नास्ति। यतः वायुवाकाशयोर्मध्ये वायोः अपि क्रियाश्रयत्वं वर्तते। परिच्छिन्नत्वं चेत् आकाशस्यापि अस्ति। अतः वेदान्तरीत्या अस्ति इति तात्पर्यम्। अतः अस्पष्टत्वं केनापि रूपेण किञ्चित् चक्षुराद्य अयोग्यत्वम् इत्यादि अभिप्रायेण अमूर्तत्वव्यवहारः तावदेव। तदेतत् सप्रपञ्चं ब्रह्मणो रूपं सन्निहितालम्बनेन इति करणेन प्रतिषेधकं नञं प्रति उपनीयते इति गम्यते। किमुक्तं? सामान्यतः शक्यते। तदेतत् सप्रपञ्चं ब्रह्मणो रूपं, ब्रह्मणः यत् सप्रपञ्चं रूपं सन्निहितालम्बनेन इति करणेन, इति शब्दः सन्निहितालम्बनः, सन्निहितं विषयीकरोति, सन्निहितं गृह्णाति। इति करणेन, इति करणेन नाम इति शब्देन प्रतिषेधकं नञं प्रति उपनीयते। नञ् भवति प्रतिषेधकः, तं प्रति उपनीयते इत्युक्ते अन्वयप्राप्यते, अन्वीयते इति गम्यते। इत्युक्ते तेन सम्बध्यते। ब्रह्म तु रूपविशेषणत्वेन षष्ठ्या निर्दिष्टं। ब्रह्म तु रूपं न, रूपविशेषणत्वेन ब्रह्मणो रूपं विशेष्यं, ब्रह्म तु तत्र विशेषणं षष्ठ्यन्तेन शब्देन निर्दिष्टं पूर्वस्मिन् ग्रन्थे। न स्वप्रधानत्वेन, इदमेव अत्र सिद्धान्तिनां युक्तिः इयं। ब्रह्मणः अत्र प्रतिषेधो नास्ति इति कथं ज्ञायते इत्युक्ते, यत् पूर्वं प्राधान्येन प्रस्तुतं तस्यैव प्रतिषेधः कर्तव्यः। यद्यत् प्रस्तुतं सर्वस्य प्रतिषेधः इति नापेक्ष्यते। ब्रह्म तु अत्र प्राधान्येन न प्रस्तुतं, किन्तु ब्रह्मणो वावद्वे रूपे इति षष्ठ्यन्तेन पदेन ब्रह्म निर्दिष्टं। प्रथमान्तेन पदेन किं निर्दिष्टं? रूपमेव निर्दिष्टं, तस्यैव विशेष्यत्वम्। एवञ्च विशेष्यत्वेन यन् उपस्थितं तदादाय प्रतिषेधसम्भवे तद्विशेषणस्यापि प्रतिषेधः आवश्यकः इति नास्ति। एवञ्च शून्यवादं बलाद् अङ्गीकृत्य ब्रह्मणोऽपि प्रतिषेधः कर्तव्यः इति शब्दमर्यादयापि न प्रतीयते इति आशयः। इयमेव मुख्या युक्तिः, नाम वाक्यन्यायः अयमेव वक्तव्यः। ब्रह्म तु रूपविशेषणत्वेन षष्ठ्या निर्दिष्टं पूर्वस्मिन् ग्रन्थे, न स्वप्रधानत्वेन। प्रपञ्चिते च तदीये रूपद्वये रूपवतः स्वरूपजिज्ञासायाम् इदमुपक्रान्तम् अथात आदेशो नेति नेति इति। एवञ्च रूपद्वयं प्रस्तुतं, ब्रह्म च प्रस्तुतं, तस्यां दशायां जिज्ञासा भवति रूपवतः ब्रह्मणः स्थितिः कीदृशी, तद् वस्तुगत्या रूपवद्वा अथवा रूपरहितं वा इति। रूपवत्वेन ब्रह्म उक्तं तर्हि जिज्ञासा जायते स्वरूपजिज्ञासायां, तस्य वस्तुगत्या स्वरूपं रूपसहितमेव वा तद्रहितं वा इत्यस्यां जिज्ञासायाम् इदमुपक्रान्तम् अथात नेति नेति इति। अथात आदेशः नेति नेति इति। तत्र कल्पितरूपप्रत्याख्यानेन ब्रह्मणः स्वरूपावेदनमिदम् इति निर्णीयते। स्पष्टम्। तदास्पदं हि इदं समस्तं कार्यं नेति नेति इति प्रतिषिद्धं। तदास्पदं, तदधिष्ठितम् इत्यर्थः। ब्रह्माधिष्ठितं हि इदं समस्तं कार्यं नेति नेति इति प्रतिषिद्धं। युक्तञ्च कार्यस्य वाचारम्भणशब्दादिभ्यो असत्वम् इति नेति नेति इति प्रतिषेधनं। वाचारम्भण अधिकरणोक्तन्यायेनापि ब्रह्मकार्यस्य प्रतिषेधनं मिथ्यात्वात् युज्यते, न तु ब्रह्मणः सर्वकल्पना मूलत्वात् इति। न चात्र इयम् आशंका कर्तव्या, कथं हि शास्त्रं स्वयमेव ब्रह्मणो रूपद्वयं दर्शयित्वा स्वयमेव पुनः प्रतिषेधति, प्रक्षालनाद्धिपङ्कस्य दूरादस्पर्शनं वरमिति। इयं शङ्का जायते खलु। किमर्थम् अत्र तत्र पूर्वं सिद्धान्तिना उक्तं, यदि ब्रह्मणः प्रतिषेधः अत्र विवक्षितः स्यात् तर्हि प्रक्षालनाद्धिपङ्कस्य इति न्यायेन ब्रह्मणः प्रतिपादनमेव न क्रियेत इति सिद्धान्तिना उक्तं। तस्मात् ब्रह्मणः प्रतिषेधो नास्ति। तर्हि पूर्वपक्षी अपि पृच्छेत्, भोः प्रपञ्चस्यापि प्रतिषेधो न युज्यते भवदुक्तन्यायेन। यदि प्रपञ्चस्य
प्रतिषेध एव विवक्षितः स्यात् तर्हि किमर्थं तस्य उपन्यासः कर्तव्यः आसीत् प्रक्षालनाधिपङ्कस्य इति न्यायविरोधात् भवता एव उक्तम् इति। शास्त्रं स्वयं प्रपञ्चस्य स्वरूपं प्रदर्श्य किमर्थं प्रतिषेधति? यथा भवता उक्तं ब्रह्मणः स्वरूपं प्रदर्श्य तस्य प्रतिषेधो न युज्यते इति, तन्न्यायः प्रपञ्चेपि योज्यताम् इति इयम् आशङ्का न कर्तव्या। कुतः? यतः नेदं शास्त्रं प्रतिपाद्यत्वेन ब्रह्मणो रूपद्वयं निर्दिशति, लोकप्रसिद्धं तु इदं रूपद्वयं ब्रह्मणि कल्पितं परामृशति, प्रतिषेध्यत्वाय शुद्धब्रह्मस्वरूपप्रतिपादनाय च इति निरवध्यम् युक्तिद्वयम् उक्तं। पश्यन्तु, ब्रह्मणः विषये शास्त्रं प्रतिपादनं कृत्वा प्रतिषेधति इत्येतत् न शक्यते, न युज्यते। कुतः? ब्रह्मणि शास्त्रमेव प्रमाणं। तर्हि शास्त्रं ब्रह्म प्रतिपादयति इत्युक्ते लोके असिद्धं प्रतिपादयति इत्यर्थः। लोके असिद्धं शास्त्रैकगम्यं प्रतिपादयति इत्युक्ते तद् उपदिशति इत्यर्थः। तदुपदिश्य अनन्तरं तस्य प्रतिषेधः क्रियते इत्युक्ते असङ्गतं भवति। प्रक्षालनाधिपङ्कस्य इति न्यायः तत्र अवतारयितुं शक्यते। प्रपञ्चस्य स्वरूपं तु शास्त्रेण न उपदिश्यते किन्तु अनूद्यते। तस्मात् शास्त्रेण उपदिश्य प्रतिषेधः कृतः इत्येतदेव नास्ति, शास्त्रेण अनूद्य प्रतिषेधः कृतः इत्येव वक्तव्यम्। अनूद्य प्रतिषेधः इति तु लोके बहुत्र अस्ति, शास्त्रेष्वपि अस्ति। अनूद्य प्रतिषिध्यते इति। तत्र अनूद्य प्रतिषेधस्थले प्रक्षालनाधिपङ्कस्य इति न्यायस्तु न सङ्गच्छते। कुतः? अनुवादः किमर्थं क्रियते इत्युक्ते प्रतिषेधाय इत्येव उत्तरं भवति। प्रतिषेध्यं प्रथमतः समर्पणीयं किल इत्येतदर्थं अनूद्यते इति। तद् मानान्तरसिद्धम् अनूद्यते चेत् दोषो नास्ति। ब्रह्मणस्तु प्रतिषेधः क्रियते इत्युक्ते ब्रह्म इति किञ्चित् लोके प्रसिद्धमेव नास्ति, तादृशं वस्तु शास्त्रेण अनूद्यते इति वक्तुं न शक्यते। यदि शास्त्रेण उच्यते तर्हि अज्ञातं बोध्यते इत्येव वक्तव्यं। तर्हि अज्ञातस्य बोधनं कृत्वा अनन्तरं प्रतिषेधः क्रियते इत्युक्ते तत् सर्वथा व्यर्थमेव भविष्यति इति प्रक्षालनाधिपङ्कस्य इति न्यायः तत्र अवतारयितुं शक्यते। प्रपञ्चप्रतिषेधविषये इदम् आपादयितुं न शक्यते इति एका युक्तिः। अपरा युक्तिस्तु प्रसिद्धैव अध्यारोपापवादन्यायेन प्रवृत्तत्वादिति। शुद्धब्रह्मस्वरूपप्रतिपादनाय च इति। शुद्धब्रह्मस्वरूपप्रतिपादनाय प्रपञ्चस्य आरोप्य निषेधः आवश्यकः इति। इयं तु युक्तिः परिभाषायां या उक्ता सा एव। यदि प्रपञ्चस्वरूपम् अप्रतिपाद्य ब्रह्मस्वरूप तस्य प्रतिषेधः क्रियेत तर्हि ब्रह्मणो अन्यत्र प्रपञ्चो वर्तते इत्याशङ्का भवेत्। ताम् आशङ्कां वारयितुं प्रपञ्चस्य ब्रह्मण्येव प्रसक्तिं सम्पाद्य उपादानोपादेयभावेन तादात्म्यं च बोधयित्वा अनन्तरं तादात्म्येनैव प्रतिषेधोऽपि वक्तव्यः। तदानीं मिथ्यात्वं सिद्ध्यति। एवञ्च निष्प्रपञ्चं ब्रह्मस्वरूपं प्रतिपादितं स्यात्, अन्यथा तु न इति इयमपि युक्तिः अत्रैव भाष्यकारैः उक्ता वर्तते। द्वौ चेतौ प्रतिषेधौ यथासङ्ख्यन्यायेन द्वे अपि मूर्तामूर्ते प्रतिषेधतः इति। इदानीम् उक्तं द्वौ प्रतिषेधौ वर्तेते, तयोः उपयोगः कः? नेति नेति नञ्द्वयम् इति शब्दश्च द्वौ इति शब्दौ किमर्थम् इत्युक्ते द्वे मूर्तामूर्ते, तत्रैव द्वयं वर्तते खलु, अतः द्वौ निषेधौ युज्यते। यद्वा पूर्वः प्रतिषेधो भूतराशिं प्रतिषेधति, उत्तरो वासनाराशिम्, एवं वा भवतु। एकः प्रतिषेधः भूतराशिप्रतिषेधः, उत्तरस्तु वासनाराशिः। वासनाराशिः इत्यस्य अस्यैव रसः इत्यादिना अन्यत् किञ्चित् उक्तं किल, तस्य प्रतिषेधाय आदित्यः अस्य रसो भवति इत्यादिना किञ्चित् सूक्ष्मं रूपम् इति रूपेण यत्किञ्चित् अधिकं वर्णितं तस्य प्रतिषेधाय द्वितीयो निषेधः इति वा वक्तुं शक्यते। वस्तुगत्या इदं सर्वं न युक्तं। वास्तविकं पक्षं वदति अथवा नेति नेति इति वीप्सेयम् इति वीप्सा इयं केवलं वीप्सैव न तु प्रतिषेधद्वयम् इति। वीप्सापक्षे प्रतिषेधद्वयम् इति नास्ति, एक एव प्रतिषेधः
वीप्सा इति शब्दस्य अर्थः कः? व्याप्तुमिच्छा वीप्सा इति। अस्य तात्पर्यं किं? यावत् किञ्चित् उत्प्रेक्ष्यते तत्सर्वं भवति इत्यर्थः इति। यावत् अत्र प्रदर्शितं तावन्मात्रं न, एवं रीत्या यत्किञ्चित् दृश्यं प्रपञ्चान्तर्गतं विषयकोटिप्रविष्टं भवता उत्प्रेक्षितुं शक्यते तत्सर्वं गृह्यतां, तस्य सर्वस्य इदम् उपलक्षणम् इत्येतत् सूचयितुं नेति नेति इत्यभ्यासः कृतः इति वीप्सा। यावत् किञ्चित् उत्प्रेक्ष्यते तत्सर्वं न भवति इत्यर्थः। परिगणितप्रतिषेधे हि क्रियमाणे यदि नैतत् ब्रह्म किमन्यत् ब्रह्म इति जिज्ञासा स्यात्। तत्र परिगणितमात्रं प्रतिषिध्यते इति पक्षस्तु न तथा युज्यते। मूर्तञ्च अमूर्तञ्च इति किञ्चित् परिगणनं कृत्वा तत् निषेधमात्रं कृतं चेत् ब्रह्म तु तदपेक्षया विलक्षणमित्येव लभ्यते, इतोपि अन्यापेक्षया विलक्षणमिति न लभ्यते। यावदत्र प्रस्तुतं तदपेक्षया ब्रह्मणो वैलक्षण्यं ज्ञायते, तत्सम्बन्धो नास्ति इति। मास्तु इतोपि अन्यत् किञ्चित् स्यात्, तेन ब्रह्म सम्बध्येत इति शङ्का अवशिष्यते। एवञ्च शुद्धं निर्गुणं स्वरूपं नैव बोधितं स्यात्। वीप्सायां तु सत्यां समस्तस्य विषयजातस्य प्रतिषेधात् अविषयः परमात्मा ब्रह्म इति जिज्ञासा निवर्तते। इतः परं जिज्ञासा एव नावशिष्यते। तस्मात् प्रपञ्चमेव ब्रह्मणि कल्पितं प्रतिषेधति परिशिनष्टि ब्रह्म इति निर्णयः इति। प्रपञ्चमेव प्रतिषेधति न तु ब्रह्म, ब्रह्मण तु परिशेष एव भवति। इतश्च एष एव निर्णयः। यतः इत्युक्ते इदानीं सूत्रस्य एकः अंशः व्याख्यातः। ततो ब्रवीति च भूयः इति अंशः अवशिष्यते। प्रकृतैतावत्वं हि प्रतिषेधति। प्रकृतैतावत्वं, प्रकृतं यत् एतावत्वम्, एतावत्वं नाम वीप्सया लब्धं विषयजातम् इत्यर्थः। एतावत्वम् इति, एतावत् इति यत् प्रकृतं तदेव खलु प्रतिषेधति, न तु ब्रह्मणः अत्र प्रतिषेधो वर्तते इति सूचयति। तर्हि ब्रह्मणोपि प्रतिषेधो वर्तते इति उक्त्वा पूर्वपक्षः कर्तव्यः इति सूत्रकारेण सूच्यते। प्रकृतैतावत्वं खलु प्रतिषेधति हि इति खलु खलु इत्यर्थे। प्रकृतैतावत्वं हि प्रतिषेधति ततो ब्रवीति च भूयः इति। तत् किं? ततो ब्रवीति च भूयः। इतश्च एष एव निर्णयः। यतः ततः प्रतिषेधात् भूयो ब्रवीति अन्यत् परमस्ति इति। अभावावसाने हि प्रतिषेधे क्रियमाणे किं परमस्ति इति ब्रूयात्। तत्र एषा अक्षरयोजना उच्यते। इदानीं नेति नेति इति ब्रह्म आदिश्य तमेव आदेशं पुनर्निर्वक्ति नेति नेति इत्यस्य कोऽर्थः इति व्याख्यानं करोति श्रुतिरेव स्वयं। न ह्येतस्मात् ब्रह्मणः व्यतिरिक्तमस्ति इत्यतः नेति नेति इत्युच्यते, न पुनः स्वयमेव नास्ति इत्यर्थः इति। इदं श्रुत्या एव स्पष्टीकृतमिति। नातः परमस्ति इति। अतः ब्रह्मणः सकाशात् अन्यत् किमपि नास्ति इति तत्र स्पष्टं ज्ञायते। न ह्येतस्मात् ब्रह्मणः व्यतिरिक्तमस्ति इत्यतः नेति नेति इत्युच्यते। नेति नेति इति कुतः उक्तं? ब्रह्म व्यतिरिक्तं किमपि नास्ति इत्यभिप्रायेण उक्तं, न पुनः स्वयमेव नास्ति इति, ब्रह्मैव नास्ति इत्यभिप्रायेण नोक्तम् इति अर्थः लभ्यते। तच्च दर्शयत्यन्यत् परम् अप्रतिषिद्धं ब्रह्म अस्ति इति। तेन किं ज्ञायते? नातः परमस्ति इति कथनेन भूयः तदेव वदति इति। प्रकृतैतावत्वं हि प्रतिषेधति ततो ब्रवीति च भूयः। भूयः ब्रवीति। किं ब्रवीति इत्युक्ते इतः परम् अन्यन्नास्ति इति ब्रवीति। तेन ज्ञायते ब्रह्म अस्ति इति। ब्रह्म व्यतिरिक्तस्यैव अयं निषेधः इति सम्यक् लभ्यते। यदा पुनः एवम् अक्षराणि योज्यन्ते न ह्येतस्मात् इति न इति प्रपञ्चप्रतिषेधरूपात् आदेशनात् अन्यत् परः आदेशनं ब्रह्मणोऽस्ति तदा ततो ब्रवीति च भूयः इत्येतत् नामधेयविषयं योजयितव्यम्। अथ नामधेयं सत्यस्य सत्यमिति प्राणा वै सत्यं तेषामेष सत्यम् इति च ब्रवीति इति हि ब्रवीति इति। इदं किमुक्तम् इत्युक्ते द्वेधा योजनं कर्तुं शक्यते अस्य सूत्रस्य। यदा पुनः एवम् अक्षराणि योज्यन्ते कथं? न ह्येतस्मात् इति न इति प्रपञ्चप्रतिषेधरूपात्। एतस्मात् इत्युक्ते
इति प्रपञ्चप्रतिषेधरूपात् आदेशनात् अन्यत् पर आदेशनं ब्रह्मणः अस्ति इत्युक्ते ब्रह्मणः एतदपेक्षया अन्यः उपदेशप्रकारो नास्ति इत्यर्थः। नैतस्मात् परमस्ति इत्युक्ते इतः अन्यः उपदेशप्रकारः ब्रह्मणः नास्ति, ब्रह्मणः उपदेशः एवमेव कर्तव्यः इति अपरा व्याख्या। नैतस्मात् परमस्ति इति कुत्र अस्ति? अत्रैव श्रुतौ। अस्ति, अग्रे अस्ति, नातः परमस्ति, नैतस्मात् परमस्ति इति न, भाष्ये न नातः परमस्ति अस्ति, वाक्यं वर्तते, तस्य अर्थः उच्यते तदेव। नातः परमस्ति इति वाक्यमेव ततो ब्रवीति च भूयः इत्यस्य सूत्रेण सङ्गृहीतं। ततो ब्रवीति च भूयः, श्रुतिः तदनन्तरमपि ब्रवीति। किं ब्रवीति? नातः परमस्ति इति ब्रवीति इति। अनेन किं ज्ञायते? नातः परमस्ति इत्युक्ते ब्रह्मणः अपेक्षया अन्यं नास्ति इति निषेधस्य, नेति नेति इति निषेधस्यैव अर्थं स्पष्टयति इति एकं व्याख्यानं। तथा च नातः परमस्ति इत्यस्य अर्थान्तरं न, नेति नेति इत्यनेन यो निषेधः कृतः तमेव निषेधं स्पष्टीकरोति। इतः अन्यं नास्ति, ब्रह्मापेक्षया अन्यत् किमपि मूर्तं च यदि यत्किञ्चित् प्रकृतं तन्नास्ति इति नातः परमस्ति इत्यस्य अर्थः इति एका व्याख्या। द्वितीया व्याख्या तु एतदपेक्षया अन्यः ब्रह्मणः उपदेशप्रकारो नास्ति, नातः परमस्ति इत्यस्य अर्थः अयमेव उपदेशप्रकारः इति वा योजयितुं शक्यते। ततो ब्रवीति च भूयः इत्येतत् तदानीं ततो ब्रवीति च भूयः इत्येतत् नामधेयविषयं योजयितव्यम्। इदानीं किं कर्तव्यं? ततो ब्रवीति च भूयः, भूयः तदेव ब्रवीति इति सूत्रस्य अर्थः। अत्र किञ्चित् अवधानतया ज्ञातव्यं। ततो ब्रवीति च भूयः इति सूत्रे वर्तते। सूत्रे विद्यमानस्य ततो ब्रवीति च भूयः इत्यस्य अर्थः कः? भूयः इत्यस्ति, भूयः इत्युक्ते पुनः इति, पुनः तदेव ब्रवीति, ततः तदनन्तरं भूयः ब्रवीति इति सूत्रस्य अर्थः। ततः इत्युक्ते नेति नेति इति निषेधस्य अनन्तरं भूयः ब्रवीति च, पुनः ब्रवीति इति सूत्रस्य अर्थः। पुनः ब्रवीति इति श्रुत्वा किं प्रतीयते? यत् पूर्वमुक्तं तदेव स्पष्टीकरोति, पुनः वदति, स्पष्टीकरणाय श्रुतिरेव स्वयं वदति इति। एवं सूत्रस्य अर्थः। एतादृशरीत्या सूत्रं कदा योजयितुं शक्यते इत्युक्ते नातः परमस्ति इति वाक्यस्य अर्थः नेति नेति इत्यस्य स एव अर्थश्चेदेव इदं वक्तुं शक्यते। प्रथमव्याख्यानपक्षे एव सम्भवति। नातः परमस्ति इति वाक्येन नेति नेति इति वाक्येन यदुक्तं तदेव उच्यते इति पक्षे एवं सूत्रार्थः योजयितुं शक्यते। परन्तु इदानीं द्वितीयं व्याख्यानं कृतं खलु, द्वितीयं व्याख्यानं सूत्रस्य व्याख्यानं न, द्वितीयं व्याख्यानम् इत्युक्ते नातः परमस्ति इति वाक्यस्य व्याख्यानं। नातः परमस्ति इति कथं व्याख्यातम्? एतदपेक्षया अन्यः आदेशो नास्ति, ब्रह्मणः उपदेशप्रकारः अयमेव इति तत्र नातः परमस्ति इत्यस्य अर्थः। एवं यदा नातः परमस्ति इत्यस्य वाक्यस्य अर्थो व्याख्यायते तदानीं सूत्रस्य कोऽर्थः? ततो ब्रवीति च भूयः इत्यस्य सूत्रस्य कः अर्थो वक्तुं शक्यते इत्युक्ते अन्य एव अर्थो वक्तव्यः इदानीं, तदुच्यते इदानीं। ततो ब्रवीति च भूयः इत्येतत् नामधेयविषयं योजयितव्यं। नामधेयविषयं योजयितव्यं वा? कोऽर्थः इत्युक्ते नामधेयपदघटितं वाक्यम् अग्रे वर्तते, तदभिप्रेत्य ब्रवीति च भूयः इति सूत्रकारेण उक्तम् इति। किं तद्वाक्यम्? अथ नामधेयं सत्यस्य सत्यमिति प्राणा वै सत्यं तेषामेष सत्यम् इति हि ब्रवीति इत्यर्थः। तच्च ब्रह्मावसाने प्रतिषेधे समञ्जसं भवति इत्युक्ते अयं प्रतिषेधः ब्रह्मावसानः, ब्रह्मणि पर्यवस्यन् अयं प्रतिषेधः इत्येतत् वक्तुमेव अथ नामधेयं सत्यस्य सत्यमिति। नामधेयपदम् अत्र वाचारम्भणं विकारो नामधेयम् इत्यत्र यथा नामधेयपदं तद्वदेव
अथ नामधेयम् इत्युक्त्वा नाम विषयनिर्देशं कृत्वा सत्यस्य सत्यम् इति प्राणा वै सत्यं तेषामेष सत्यं सत्यस्य सत्यम् इत्युक्तं किं सत्यं प्राणा वै सत्यं तेषामेष सत्यम् इत्यनेन नाम व्यावहारिकसत्यापेक्षया प्राण इति तु उपलक्षणं प्राणाः इति तु उपलक्षणं प्रकृतानुसारेण प्राणाः इत्युक्तं तावदेव प्रकृतं तदेव आसीत् इति कृत्वा प्राणाः इत्युक्तं तेषाम् एष सत्यम् इति सिद्धान्तलेशङ्करेपि उक्तं मन्मथः इत्यादिवत् इदं परमार्थसत्यम् इति ब्रह्म दर्शयति तस्मात् तस्य निषेधो न कर्तव्यः तदन्यस्यैव निषेधः कर्तव्यः इत्येवम् अनेन वाक्येनापि इदमेव स्पष्टीकृतम् इति ततो ब्रवीति च भूयः इति सूत्रस्य अर्थः योजनीयः तच्च ब्रह्मावसाने प्रतिषेधे समञ्जसं भवति किं ब्रह्मण एव पारमार्थिकसत्यत्वम् इति यत् श्रुत्या सूचितं यद्यपि साक्षात् नोक्तं परन्तु तेषामेष सत्यम् इत्यादि कथनेन सूचितम् इदञ्च सूचनम् अस्मदुक्त अर्थस्वीकारे एव सङ्गच्छते अभावावसाने तु प्रतिषेधे किं सत्यस्य सत्यमित्युच्येत इति इत्युक्ते अभावावसानं प्रतिषेधं नाम शून्यवादपर्यवसायी प्रतिषेधः यदि आश्रयेत तर्हि सत्यस्य सत्यम् इति किमपि न निर्देष्टुं न स्यात् किमपि न स्यात् तस्मात् ब्रह्मावसानोऽयं प्रतिषेधः ब्रह्मावसानो नाम ब्रह्मपरिशेषकः अयं प्रतिषेधः न अभावावसानः अध्यवस्यामः इति तदव्यक्तमाह हि यत् प्रतिषिद्धात् प्रपञ्चजातात् अन्यत् परं ब्रह्म तदस्ति चेत् कस्मान्न गृह्यते इति इदानीम् अधिकरणस्य विषयस्तु समाप्तः किञ्चित् परिशिष्टं तत्र सन्दिह्यमानं सर्वं वेगेन पठितुं शक्यते तत्र क्लेशः कोऽपि नास्ति यत् प्रतिषिद्धात् प्रपञ्चजातात् अन्यत् परं ब्रह्म तदस्ति चेत् कस्मान्न गृह्यते इति सरलः प्रश्नः उच्यते अव्यक्तं तदव्यक्तमाह हि तत् अव्यक्तम् अनिन्द्रियग्राह्यं सर्वदृश्यसाक्षित्वात् आहह्येवं श्रुतिः न चक्षुषा गृह्यते नापि वाचा नान्यैर्देवैः देवशब्देन इन्द्रियाणि उच्यन्ते अन्यैः इन्द्रियैरपि नोच्यते न गृह्यते तपसा कर्मणा वा इति तपसा वा न गृह्यते कर्मणापि न गृह्यते तत्र न विषयीक्रियते इत्यर्थः स एष नेति नेत्यात्मा अगृह्यो न हि गृह्यते यत्तदद्रेश्यम् अग्राह्यं यदा ह्येष एतस्मिन् अदृश्ये अनात्मीये अनिरुक्ते अनिलयने इत्याद्या स्मृतिरपि अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयम् उच्यते एवमाद्या अस्तु अपि च सम्राधने प्रत्यक्षानुमानाभ्याम् अपि च एनमात्मानं निरस्तसमस्तप्रपञ्चम् अव्यक्तं सम्राधनकाले पश्यन्ति योगिनः इति अत्यन्तम् अगोचरमित्यपि न तत्र सम्राधनकाले पश्यन्ति सम्राधनं भक्तिध्यानप्रणिधानं यद्यत् तत्र मोक्षसाधनं अन्तरङ्गसाधनं गृहीतं तत्सर्वं सम्राधनशब्देन सङ्गृह्यते प्राधान्येन निदिध्यासनं विषयीक्रियते तत्र प्रणिधानमात्रेण एकाग्रचित्तैः योगिभिः तत् ग्रहीतुं शक्यते निर्गुणं स्वरूपं तैः साक्षात् क्रियते इति यावत् कथं पुनरवगम्यते सम्राधनकाले पश्यन्ति इति प्रत्यक्षानुमानाभ्यां श्रुतिस्मृतिभ्याम् इत्यर्थः तथा हि श्रुतिः नाम एतादृशं ब्रह्मस्वरूपं सर्वथा साक्षात्कार अयोग्यम् इति अभिप्रायो नास्ति समाधौ पश्यन्ति इत्यर्थः योगिनः समाधौ पश्यन्ति समाधि इति शब्देन अन्ततो गत्वा अखण्डाकारवृत्तिदशा उच्यते चेदपि विरोधो नास्ति तत्र निदिध्यासनम् उच्यते चेदपि विरोधो नास्ति निदिध्यासनकालेपि पश्यन्ति इति वर्तते निदिध्यासनकाले एव समाधिर्जायते अखण्डाकारवृत्तिर्जायते तदभिप्रायेण सूत्रं योजनीयम् भक्तिध्यानप्रणिधानं ध्यानादिकं सर्वं गृह्यते भक्तिः इत्युक्ते अन्तःकरणवृत्तिविशेषः माहात्म्यज्ञानपूर्वकः स्नेहाख्यः अन्तःकरणवृत्तिविशेषः भक्तिः ध्यानम् अवधानेन प्रत्ययावृत्तिः ताभ्यां परमात्मनि चित्तस्य प्रणिधानं स्थापनम् एतत् सर्वं तत्र दर्शनोपायत्वेन उक्तं तावदेव एवञ्च चक्षुषा न पश्यति इति कृत्वा नास्ति इति न
स्नेहाख्य अन्तःकरणवृत्तिविशेषः बुद्धिः इति वा? एवं स्नेहः तत्र रागविशेषः। एवं सा त्वस्मिन् परमप्रेमरूपा इत्युक्तं खलु नारदेन। एवं भक्तिसूत्रे। तदेव पराञ्चिखानि वितरणत् स्वयंभूस्तस्मात् परान् पश्यति नान्तरात्मन् कश्चित् धीरः प्रत्यगात्मानम् ऐक्षदावृत्तचक्षुरमृतत्वमिच्छन् इति ज्ञानप्रसादेन विशुद्धसत्त्वः ततस्तु तं पश्यते निष्कलं ध्यायमाना इति चैवमाद्या स्मृतिरपि यं विनिद्राजितश्वासाः सन्तुष्टाः संयतेन्द्रियाः ज्योतिः पश्यन्ति युञ्जानाः तस्मै योगात्मने नमः। योगात्मने नमः, योगैकगम्याय नमः इत्यर्थः। योगिनस्तं पश्यन्ति भगवन्तं सनातनम् इति चैवमाद्या। एवञ्च किं जातं, साक्षात्कर्तुमेव अयोग्यं न इति तु शङ्का न कर्तव्या। साक्षात्कर्तुं योग्यं भवति शास्त्रोक्तैः साधनैः इत्येवं सूत्रेण उच्यते। ननु संराध्यसंराधकभावाभ्युपगमात् परापरात्मनोरन्यत्वं स्यादिति चेत् इदमपि इयमपि आपातशङ्का। वस्तुगत्या इयं शङ्का सूत्रकारेण एतावत्पर्यन्तं परिहृता नास्ति, ऐक्यविषयिणी शङ्का। इदानीं ध्यातृध्येयभावः उक्तः। जीवस्तु ध्याता, योगिनः ध्यानं कुर्वन्ति, तेन परमात्मा साक्षात्क्रियते इत्युक्तं। तर्हि कियानपि तयोर्भेदः प्रतीयते, तर्हि ऐक्यसिद्धान्तः विरुद्धः इति शङ्कां कृत्वा समाधानं वदति। ननु संराध्यसंराधकभावाभ्युपगमात् परापरात्मनोरन्यत्वं स्यादिति नेत्युच्यते। प्रकाशादिवच्च अवैशेष्यं प्रकाशश्च कर्मण्यभ्यासात्। किमुक्तं, किमपि नास्ति, औपाधिकं भेदमादाय तत्र उपास्य उपासकभावो वा ध्यातृध्येयभावो वा व्यवस्थापयितुं शक्यते इति स्थिते वास्तविकभेदो नावश्यकः इति सूत्रकारेण उच्यते। प्रकाशादिवत् यथा प्रकाश आकाश सवितृप्रभृतयः, प्रकाशः आकाशः सविता इत्येते पदार्थाः अङ्गुलि करक उदकप्रभृतिषु कर्मसु, सूत्रे कर्मशब्दः वर्तते। कर्मणि कर्मशब्दः उपाधिपरः, न स्थानतोपि परस्य इत्यत्र स्थानशब्दः उपाधिपरतया प्रयुक्तः। अत्र तु कर्मशब्दः। कर्मसु उपाधिभूतेषु सविशेषाः इव आभासन्ते, न च स्वाभाविकीम् अविशेषात्मतां जहति। यदा ते सविशेषाः आभासन्ते तदानीमपि स्वाभाविकीम् अविशेषात्मतां न जहति, न त्यजन्ति। एवम् उपाधिनिमित्त एव अयम् आत्मभेदः। स्वतस्तु ऐकात्म्यमेव। प्रकाशादिवच्च अवैशेष्यम्, अवैशेष्यं नाम निर्गुणत्वं। प्रकाशश्च कर्मणि, कर्मणि उपाधौ प्रकाशः यदा भवति तदानीं विशेषयुक्त इव भाति, तथापि वस्तुगत्या विशेषो न, विशेषवत्वं नास्ति। स्वतस्तु ऐकात्म्यमेव। तथा हि वेदान्तेषु अभ्यासादित्यस्ति। अभ्यासेन असकृत जीवप्राज्ञयोरभेदः प्रतिपाद्यते। अभ्यासरूपेण तात्पर्यलिङ्गेनापि तत्रैव दार्ढ्यं ज्ञायते। अतः अनन्तेन तथा हि लिङ्गम्, अतोऽनन्तेन तथा हि लिङ्गम्। अतश्च स्वाभाविकत्वात् अभेदस्य अविद्याकृतत्वाच्च भेदस्य विद्यया अविद्यां विधूय जीवः परेण अनन्तेन प्राज्ञेन आत्मना एकतां गच्छति। अतः अनन्तेन इति, अनन्तेन एकतां गच्छति। तथा हि लिङ्गं सयोः वै तत्परमं ब्रह्म वेद ब्रह्मैव भवति, ब्रह्मैव सन् ब्रह्माप्येति इत्यादि। उभयव्यपदेशात् त्वाहिकुण्डलवत्। इदानीं सूत्रत्रयम्। उभयव्यपदेशात् त्वाहिकुण्डलवत्, प्रकाशाश्रयत्वाद् वा तेजस्त्वात् पूर्ववद्वा इति। तत्र मध्ये एकदेशिनां सिद्धान्त एकदेशिनाम् अभिप्रायम् उक्त्वा पूर्ववद्वा इत्यनेन सिद्धान्तः क्रियते।
जीवपरयोः भेदेन निर्देशः यः वर्तते तत्र किं कर्तव्यम् इत्युक्ते तत्र उभयव्यपदेशात् तु अहिकुण्डलवत् इति कश्चन अभिप्रायः। तस्मिन्नेव संराधकभावे मतान्तरमुपन्यस्यति स्वमतविशुद्धये क्वचित् जीवप्राज्ञयोर्भेदो व्यपदिश्यते ततस्तु तं पश्यते निष्कलं ध्यायमानः इति ध्यातृध्यातव्यत्वेन द्रष्टृद्रष्टव्यत्वेन च परात्परं पुरुषमुपैति दिव्यम् इति गन्तव्यत्वेन च यः सर्वाणि भूतानि अन्तरो यमयति इति नियन्तव्यत्वेन क्वचित्तु तयोरेव अभेदो व्यपदिश्यते तत्त्वमसि अहं ब्रह्मास्मि एषत आत्मा सर्वान्तरः एषत आत्मा अन्तर्याम्यमृतः इति तत्र एवं भेदव्यपदेशोऽप्यस्ति अभेदव्यपदेशोऽप्यस्ति किं कर्तव्यम् इत्युक्ते तत्र एवम् उभयव्यपदेशे सति यद्यभेदः एकान्ततो गृह्यते भेदव्यपदेशो निरालम्बन एव स्यात्। केचन वदन्ति तथा यद्यभेद एव पारमार्थिकः भेदस्तु पारमार्थिको न इत्युच्यते तर्हि भेदव्यपदेशः निरालम्बनो भविष्यति निर्विषयो भविष्यति अप्रामाणिको भविष्यति। अतः उभयव्यपदेशदर्शनात् अहिकुण्डलवद् अत्र तत्त्वं भवितुमर्हति इति केषाञ्चित् कल्पना। अहिकुण्डलवत् इत्यस्य अर्थः कः यथा अहिः इत्यभेदः कुण्डल आभोग प्रांशुत्वादीनि च भेदः इति भेदः एवं इहापि इति नाम अहिः नाम सर्पः कुण्डलं नाम सर्पस्यैव कुण्डलाकारेण स्थितिः कुण्डलाकारेण स्थितौ किञ्चित् वैलक्षण्यं प्रतीयते। कुण्डल आभोग प्रांशुत्वादीनि तत्र कुण्डलरूपेण स्थितिः आभोगरूपेण स्थितिः तत्र किमुच्यते भेदस्य अभेदस्य उभयोरपि वास्तविकत्वम् अस्तु इति पक्षः अयम्। औपाधिकं भेदं स्वीकृत्यैव योजनं क्रियते परन्तु उपाधिना वास्तविको भेदः क्रियते इत्यालोच्य एतत्तु इदानीं निराकृतमेव यद्यपि पूर्वाधिकरणे एव अथापि पुनः आक्षिप्य खण्ड्यते तावदेव महान् विशेषः कोऽपि नास्ति। जीवब्रह्मणोर् व्याख्याने पठामि जीवब्रह्मणोर्भेदाभेदविषयश्रुति भेदाभेदयोः पारमार्थिकत्वमुपेत्यैव व्याख्येये यथा एकस्य अहेः अहित्वेन अभेदः तस्यैव कुण्डलावस्थापन्नस्य प्रांशुत्व अवस्थापन्नात् भेदश्च पारमार्थिक एव। नाम प्रांशुरूपेण यदा तिष्ठति सर्पः दीर्घीभूय तिष्ठति इत्यर्थः तदपेक्षया कुण्डलावस्थापन्नस्य भेदः वर्तते। प्रांशुत्वविशिष्टरूपेण प्रांशुत्वविशिष्टाद् रूपादपेक्षया कुण्डलत्वविशिष्टरूपे भेदः वर्तते। प्रांशुत्वविशिष्टं कुण्डलत्वविशिष्टादन्यत् इति विशिष्टयोर्भेदः अवश्यं वक्तव्यः खलु। तद्वदेव अत्रापि जीवत्वविशिष्टस्य भेदो वर्तते अभेदस्तु न वक्तव्यः अभेदे तात्पर्यं नास्त्येव इति अभेदे तात्पर्यं नास्ति इति न एवम् इदं तत्र वाक्यान्वयाधिकरणे उक्तं खलु तद्वदेव योजनीयं। मोक्षानन्तरम् अभेदः ततः पूर्वं भेदः इत्यादि रीत्या योजनीयं। मोक्षानन्तरम् अभेदः अभेदेपि तात्पर्यम् अस्ति अभेदे तात्पर्यं नास्ति इति न श्रुतिद्वयम् उपपादयितुं खलु अयम् आगतः। तर्हि मोक्षानन्तरम् अभेदः संसारदशायां तु भेदः भेदोऽपि पारमार्थिकः अभेदोऽपि पारमार्थिकः उभयसत्यत्ववादी एवं वदति अहिकुण्डलवत् इति। प्रकाशाश्रयवद्वा तेजस्त्वात् इति व्याख्यान्तरम् अथवा प्रकाशाश्रयवत् एतत् प्रतिपत्तव्यं। यथा प्रकाशः सावित्रः तदाश्रयः सविता नात्यन्तभिन्नौ उभयोरपि तेजस्त्वाविशेषः अथ च भेदव्यपदेशभाजो भवतः एवम् इहापि इति। इदं योजनान्तरं किमिदम् इत्युक्ते भेदाभेदौ अङ्गीकृत्य भेदोऽप्यस्ति अभेदोऽप्यस्ति इति। पूर्वं कथमासीत् भेद एव संसारदशायां मोक्षदशायाम् अभेद एव इति योजनम्। इदानीं तु भेदोऽप्यस्ति अभेदोऽप्यस्ति सर्वदा केनचित् रूपेण अभेदः अन्येन रूपेण भेदः प्रकाशत्वेन रूपेण अभेदः
तद् अवान्तरवैजात्यमादाय भेदश्च इति यथा उच्यते प्रकाशाश्रयद्वा आश्रयवद्वा तेजस्त्वा इति। यथा प्रकाशः सावित्रः प्रकाशः तदाश्रयश्च सविता न अत्यन्तभिन्नौ प्रकाशाश्रययोः सवितृ तत्प्रकाशयोः उभयोरपि तेजस्त्वेन रूपेण अभेदः प्रकाश तदाश्रयत्वेन रूपेण भेदः प्रकाशत्वेन तदाश्रयत्वेन च भेदः तेजस्त्वेन च अभेदः। एवं जीवब्रह्मणोः चैतन्यात्मना अभेदः संसारित्व तदभावाभ्यां भेदः एवमेव योजनं कर्तव्यं तत् भेदाभेदश्रुत्योः योजनं कर्तव्यम् इति अन्येषां मतम्। एतद्वयम् असमीचीनम् इत्युक्त्वा पूर्ववद्वा इति सिद्धान्तः क्रियते। यथा वा पूर्वमुपन्यस्तं प्रकाशादिवच्च अवैशेष्यमिति तथैव एतत् भवितुमर्हति। नाम उपाधिना भ्रमः जायते। एवञ्च अभेद एव वास्तविकः, भेदस्तु भ्रान्तिकल्पितः इत्येव वक्तव्यम्। कुतः इत्युक्ते भेदश्रुतीनां तत्र तात्पर्यं नास्ति, अनूद्यमानत्वात्। भेदस्तु न उपदिश्यते। यदि भेदोऽपि उपदिश्यते अभेदोऽपि उपदिश्यते इति स्यात् तर्हि उभयोरपि उपदिश्यमानत्वात् श्रुतौ तत्र तात्पर्यमस्ति इति कृत्वा उभयोरपि पारमार्थिकत्वमादाय एव व्यवस्था कर्तव्या इति भवता वक्तुं शक्यमासीत्। परन्तु तथा नास्ति। भेदस्तु अनूद्यते न उपदिश्यते, अभेदश्च उपदिश्यते। भेदोऽपि अनूद्यमानः भेदश्रुतिः इति का श्रुतिरस्ति? जीवेन परमात्मा उपास्यः ततस्तु तं पश्यति इत्यादिकम्। अयं द्रष्टा सः दृश्यः, एवं रीत्या वर्तते वाक्यानि। जीवपरमात्मनोर्भेदो वर्तते इत्येवं रूपेण भेदोपदेशोऽपि नास्ति। भेदोपदेशः इति माध्वैः कः उपदेशः उच्यते? माध्वैर्वा अन्यैर्वा द्वैतिभिः कः उपदेशः उच्यते इत्युक्ते जीवपरमात्मनोः उपास्य उपासकभावादिपुरस्सरं प्रतिपादनं यद्वर्तते तदेव भेदोपदेशः इति न उच्यते। न तु साक्षात् भेदस्य उपदेशो वर्तते। अभेदस्य तु उपदेशः तथा नास्ति। तत्त्वमसि इति साक्षादेव अभेदं प्रतिपादयति। सामानाधिकरणेन निर्देशे सति संसर्गविधया अभेदो भासते। यद्यपि संसर्गतात्पर्यकं वाक्यं नास्ति, तथा अखण्डार्थतात्पर्यकमेव वाक्यं, परन्तु द्वारीभूतबोधे संसर्गो भासते इति कृत्वा अभेदसंसर्गोऽपि भासते एव। अभेदसंसर्गभानपूर्वकं प्रथमतः बोधो जायते, अनन्तरमेव पर्यवसानगत्या अखण्डार्थबोधो जायते इति अस्माभिः प्रक्रिया उच्यते। तर्हि तत्त्वमस्यादिवाक्येन साक्षात् अभेदस्य उपदेशः क्रियते इति वक्तुं शक्यते। लोकतः अप्राप्तत्वात् अभेदस्य संसर्गविधया भानसम्भवाच्च पश्चात् अभेदः स्वरूपमित्युच्यते। अभेदः स्वरूपमिति यदा उच्यते तदानीमपि स्वरूपं भासते एव। स्वरूपस्यैव उपदेशः अयमिति रीत्या अभेदोपदेशः इति वक्तुं शक्यते। वस्तुगत्या द्वारीभूतबोधे अभेदस्य संसर्गविधया भानम् आवश्यकं। तदा एव भेदविरोधी बोधः सः भविष्यति। अस्तु, एवञ्च किं जातम् इत्युक्ते अभेदस्य तात्पर्यविषयत्वमस्ति लोके असिद्धत्वात् साक्षात् तदुपदेशस्य वाक्यस्य सत्त्वाच्च। भेदे तु तात्पर्यं नास्ति। कुतः? भेदस्य साक्षात् उपदेशः क्वापि नास्ति। अस्ति चेदपि तत्र तात्पर्यं न भवति। कुतः? भेदस्य लोकसिद्धत्वात्। निषेधेन बाध्यत्वाच्च। भेदनिषेधाय श्रुतेश्च सन्ति। भेदनिन्दापराण्यपि वाक्यानि भवन्ति। एवञ्च एतत् सर्वं यदा पर्यालोचयामः तदानीं भेदाभेदयोरुभयोरपि समं स्थानं दातव्यमिति नास्ति। तस्मात् उभयोरपि सत्यत्वमादाय यद्यत् योजनं परमते प्रसक्तं तत्सर्वं नावश्यकम्, अयुक्तमेव इति पूर्ववद्वा इति उच्यते। यथा वा पूर्वमुपन्यस्तं प्रकाशादिवच्च अवैशेष्यमिति तथैवेतत् भवितुमर्हति। तथा हि अविद्याकृतत्वात् बन्धस्य विद्यया मोक्षः उपपद्यते। तदानीमेव उपपद्यते नान्यथा। यदि बन्धस्तु पारमार्थिकः स्यात् तर्हि यत् पारमार्थिकं तद् विद्यया न निवर्तते इति व्याप्तिरस्ति।
यद्यत् पारमार्थिकं तन् न निवर्तते इति न व्याप्तिर्न विद्यया न निवर्तते इति व्याप्तिरस्ति यद् अविद्याकृतमेव विद्यया निवर्तते विद्यया निवर्तते चेत् अविद्याकृतमिति वक्तव्यं तर्हि अविद्याकृतत्वादेव तस्य अपारमार्थिकत्वं लब्धं भवति एवञ्च यदि विद्यया न निवर्तते तर्हि मोक्षोऽपि न भवति यतः मोक्षं प्रति साधनत्वेन विद्यैव उपदिष्टा श्रुतौ न तु अन्यत् किमपि विद्यया यदि पारमार्थिकं नाम इदानीं पारमार्थिकमिति भवता ब्रह्म इति मनसि निधाय न वक्तव्यं विद्यमानमित्यर्थः घटपटादिकं साक्षात् साधारणमुक्तं यथा लोके इदानीं तत् यदा प्रतिपक्षिणा सह वादकाले तथैव खलु वक्तुं शक्यते तस्य तु पारमार्थिकमिति विशिष्य ग्रहणं तु पश्चात् वक्तव्यं लोकप्रसिद्धं पारमार्थिकं लोकप्रसिद्धं लौकिकपारमार्थिकं तच्च घटादिकं विद्यया निवर्तते वा इति प्रतीयते वा न प्रतीयते कर्मणा निवर्तते इति वक्तव्यं परन्तु तदपि विद्यया निवर्तते इति श्रुतिर्वदति तेन किं वक्तव्यं तदपि पारमार्थिकं न इति वक्तव्यमिति पारमार्थिकं न इति वक्तव्यं कुतः विद्यया निवर्त्यत्वम् उच्यते इति कृत्वा अविद्याकार्यत्वं वक्तव्यं यदि अविद्याकार्यं न स्यात् तर्हि पारमार्थिकं न विद्यया निवर्त्यं न स्यात् अस्तु कर्मणैव निवर्तताम् इत्युक्ते कर्मणः मोक्षोपायत्वं श्रुतिर्नाङ्गीकरोति इति यदि पुनः परमार्थत एव बद्धः कश्चिदात्मा अहिकुण्डलन्यायेन परमात्मनः परस्य आत्मनः संस्थानभूतः प्रकाशाश्रयन्यायेन वा एकदेशभूतः अभ्युपगम्येत पश्यतु इदानीं न्याययोः स्पष्टीकरणं कृतम् अहिकुण्डलन्यायेन परमात्मनः संस्थानभूतः जीवात्मा नाम अहिकुण्डलन्यायेन परमात्मनः कश्चन वास्तविकः अंशः विशिष्टाद्वैतसिद्धान्तः एवमेव अस्ति विशिष्टाद्वैतसिद्धान्तं ज्ञात्वा नोक्तं परन्तु तथैव अस्ति तद् अहिकुण्डलन्यायेनैव ते योजयन्ति परमात्मनः शरीरस्य एकदेशः जीवात्मा इति वदति अहिकुण्डलन्यायेन परमात्मनः संस्थानभूतो वा प्रकाशाश्रयन्यायेन वा एकदेशभूतः अभ्युपगम्येत ततः पारमार्थिकस्य बन्धस्य तिरस्कर्तुमशक्यत्वात् मोक्षशास्त्रवैयर्थ्यं प्रसज्येत न चात्र उभावपि भेदाभेदो श्रुतिः तुल्यवत् व्यपदिशति तदेव भेदाभेदौ उभावपि समकक्ष्यं समबलमिव श्रुतिः यदि उपदिशति तर्हि किञ्चित् आलोचयितुं शक्यते तदपि नास्ति खलु इति अभेदमेव हि प्रतिपाद्यत्वेन निर्दिशति भेदं तु पूर्वप्रसिद्धमेव अनुवदति अर्थान्तरविवक्षया यदा अनुवदति तर्हि अनुवादः किमर्थं क्रियते तत्सम्बन्ध्य अन्यत् किञ्चित् बोधनीयमिति एतदर्थम् अनुवादः क्रियते तर्हि विधेयम् अन्यदेव कल्पनीयम् इति अनुवादस्तु निषेधाय इति तर्हि निषेध एव अत्र विधेयः निषेध एव अत्र विधेयो नाम अज्ञाततया बोधनीयः इति तस्मात् प्रकाशादिवत् च अवैशेष्यम् इत्येष एव सिद्धान्तः पूर्ववद्वा इत्युक्ते प्रकाशादिवत् च अवैशेष्यम् इति यत् पूर्वमुक्तं तदेव स्वीकर्तव्यम् इति पूर्ववद्वा इति सूत्रं कृतं प्रतिषेधाच्च इतश्च एष एव सिद्धान्तः यत्कारणं परस्मादात्मनः अन्यं चेतनं प्रतिषेधति शास्त्रं नान्योतोऽस्ति द्रष्टा इत्येवमादि जीवं प्रतिषेधति शास्त्रं नान्योतोऽस्ति द्रष्टा इति कथं जीवस्य प्रतिषेधो नाम कोऽर्थः जीवस्तु स्वरूपेण प्रतिषेद्धुम् अशक्यः तर्हि विशिष्टरूपेण प्रतिषिध्यते इति वक्तव्यं नान्यो द्रष्टा नास्ति अन्यः द्रष्टा नास्ति इति साक्षात् निषेधस्तु विशिष्टे पर्यवस्यति विशिष्टविषयकः प्रतीयते परन्तु पर्यवसानं तु विशेषणे विशिष्टे न पर्यवस्यति पर्यवसानं तु विशेषणे इति वक्तव्यं तस्मात् विशिष्टरूपेण जीवः प्रतिषिध्यते इत्यस्यापि विशेषणं प्रतिषिध्यते इत्येव पर्यवस्यति स्वरूपं तु सिद्ध्यति स्वरूपं ब्रह्माभिन्नम् इति सिद्ध्यति अथ आदेशो नेति नेति तदेतत् ब्रह्म अपूर्वमनपरमनन्तरमबाह्यम् इति च ब्रह्मव्यतिरिक्तप्रपञ्चनिराकरणात् ब्रह्ममात्रपरिशेषाच्च
एष एव सिद्धान्त इति गम्यते। ओम नमो बुद्धः शम्भुः। संवर्णः जन्मः तन्निवासः जन्मः